गरुडदण्डकमु श्रीमान्वेङ्कटनाधार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि नमः पन्नगनद्धाय वैकुण्ठवशवर्तिने गरुत्मते गरुडमखिलवेदनीढाधिरूढं द्विषत्पीडनोत्कण्ठिताकुण्टवैकुण्ठपीटीकृतस्कन्धमीडे स्वनीडा गतिप्रेतरुद्रासुकीर्तिस्तना भोगगाढोपगूढं स्फुरत्कण्टकव्रात वेधव्यधा वेपमानद्विजिह्वादिपाकल्पविष्पार्यमानस्फुटा वाटिका रत्नरोचिच्छटा राजिनीराजितं कान्तिकल्लोलनीराजितम् जयगरुडसुपर्णदर्वीकराहारदेवाधिपाहार हारिन्दिवौ कस्पति क्षिप्तदम्बोलिदाराकिना कल्पकल्पान्तवातूलकल्पोदयानल्पवीरायुतोद्यच्चमत्कार धैत्यारि जैत्रध्वजारोहनिर्धारितोत्कर्षसङ्कर्षणात्मन् गरुत्मन्मरुत्पञ्चकाधीशसत्याधिमूर्ते न कश्चित्समस्ते नमस्ते पुनस्ते नमः नम इदमजहत्सपर्याय पर्याय निर्यातपक्षानिलास्पालनोद्वेलपाधोऽधिवीची चपेटाहताघाधपातालभाङ्कारसङ्क्रुद्धनागेन्द्र पीडाश्रुणीभावभास्वन्नकस्वेनये छण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे वज्रिनेदं श्रया तुभ्यमध्यात्मविद्या विधेया विधेया भवद्धास्यमापादये धाश्च मे अनुरनुगतपक्षिवक्त्रस्फुरत्तारकस्त्रावकश्चित्रभानुप्रिया सेकरस्त्रायतां न स्त्रिवर्गापवर्गः प्रसूतिः परव्यो मधामन्नवलद्वेषिदर्पज्वलद्वालकिल्यप्रतिज्ञावतिर्न स्थिरां परां भक्तिधेनुम् जगन्मूलकन्दे मुकुन्दे महानन्ददोद्ग्रीं दधीधा मुधा का महीना महीना महीनान्तकषत्रिंशद्गणचरणो नरपरिपाटीनवीनगुम्भगणः विष्णुरधण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम् विचित्र सिद्धिध सोय वेकटेश विपक्षित वे गीतो गरुड़ दंडक